श्रीगुरुभ्यो नमः। मूकसारम्। राकाचन्द्रसमानकान्तिवदना नाकाधिराजस्तुता मूकानामपि कुर्वती सुरधुनी निकाशवाग्वैभवम्। श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सताम् एका पुण्यपरम्परा पशुपतेः आकारिणी राजते। जाता शीतलशैलत सुकृतिनां दृश्या परं देहिनां लोकानां क्षणमात्र संस्मरणतः संतापविच्छेदिनी आश्चर्यं बहुखेलनं वितनुते नैश्चल्यमाबिभ्रति कम्पायास्तटसीं निकापि तटिनी कारुण्यपाथोमयी परामृतझरी प्लुता जयति नित्यमन्तश्चरी भुवामपि बहिश्चरी परमसंवितेगात्मिका महद्भिरपरोक्षिता सततमेव काञ्चीपुरे ममान्वहमहं मतिः मनसि भातु माहेश्वरी चराचर जगन्मयीं सकलहृन्मयीं चिन्मयीं गुणत्रयमयीं जगत्त्रयमयीं त्रिधामामयीं परापरमयीं सदा दशदिशां निशाहर्मयीं परां सततसन्मयीं परमचिन्मयीं शीलये भवाम्बोधौ नौकां जडिमविपिने पावकशिखां प्रणम्रेन्द्रादीनाम् अतिमुकुटमुक्तं सकलिकां जगत्तापे ज्योत्स्नाम् अकृतकवचः पञ्जरपुटे शुकस्त्रीं कामाक्ष्याः मनसि कलये पादयुगलीं पराविद्या हृद्याश्रित मदनविद्यामरकद प्रभानीलालीला परवशितशूलायुधमनाः तमः पूरं दूरं चरणनतपौरन्दरपुरी मृगाक्षी कामाक्षी कमलतरलाक्षी नयतु मे समरविजयकोटि साधकानन्दधाटी मृदुगुणपरिपेटी मुख्यकादम्बवाटी मुनिनुतपरिपाटी मोहिता जाण्डकोटी परमशिववधूटी पातु मां कामकोटी यस्या वाटी हृदयकमलं कौसुमीयोगभाजां यस्याः पीठी सततशिशिरा शीकरैर्माकरन्दैः यस्याः पेटी श्रुतिपरिचलन् मौलिरत्नस्य काञ्ची सा मे सोमाभरणमहिषी साधयेत् काङ्क्षितानि कुण्डलिकुमारि कुटिले चण्डिचराचर सवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अभिधाकृतिर्भिधाकृतिः अजिताकृतिरभिजिताकृतिर्मातः अनहंता त्वमहंता भ्रमयसि कामाक्षि शाश्वती विश्वम् अन्तरपि बहिरपि त्वं जन्तुततेः अन्धकान्तकृदहं ते चिन्तितसन्तानवतां सन्दतमपि तन्तनीषि महिमानम् गिरां दूरौ चोरौ जडिमतिमिराणां कृतजगत् परित्राणौ शोणौ मुनिहृदयलीलैकनिपुणौ नखैस्मेरौ सारौ निगमवचसां गण्डितभव
ग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये जपालक्ष्मी शोणः जनितपरमज्ञाननलिनी विकासव्यासङ्गः विफलितजगज्जाड्यगरिमा मनःपूर्वाद्रिं मे तिलकयतु कामाक्षि तरसा तमस्काण्डद्रोही तव चरणपाथोजरमणः वरीवर्तुस्थे मां त्वयि मम गिरां देवि मनसः नरीनर्तु प्रौढा वदनकमले वाक्यलहरी चरीचर्तु प्रज्ञां जननि जडिमानः परजने सरीसर्तु स्वैरं जननि मयि कामाक्षि करुणा नीलोऽपि रागमधिकं जनयन् पुरारेः लोलोऽपि भक्तिमधिकां दृढयन्नराणां वक्रोऽपि देवि नमतां समतामि तन्वन् कामाक्षि नृत्यतु मयि त्वदपाङ्गपातः अत्यन्तशीतलमतन्द्रयतु क्षणार्धम् अस्तोकविभ्रममनङ्गविलासकन्दम् अल्पस्मितादृतम् अपारकृपाप्रवाहम् आक्षिप्ररोहम् अचिरान्मयि कामकोटि कैवल्यदाय करुणारसकिङ्कराय कामाक्षि कन्तलित विभ्रमशङ्कराय आलोकनाय तव भक्त शिवङ्कराय मातर्नमोऽस्तु परतन्त्रित शङ्कराय संसारघर्म परिताप जुषां नराणां कामाक्षि शीतलतराणि तवेक्षितानि चन्द्रातपन्ति घनचन्दनकर्दमन्ति मुक्ता गुणन्ति हिमवारि निषेचनन्ति बाणेन पुष्पधनुषः परिकल्प्यमान त्राणेन भक्तमनसां करुणाकरेण कोणेन कोमलदृशस्तव कामकोटि शोणेन शोषय शिवे मम शोकसिन्धुम् अज्ञातभक्तिरसम् अप्रसरद्विवेकम् अत्यन्तगर्वम् अनधीतसमस्तशास्त्रम् अप्राप्तसत्यम् असमीपगतं च मुक्तेः कामाक्षि मामवतु ते करुणाकटाक्षः इन्धाने भववीतिहोत्र निवहे कर्मौघचण्डानिल प्रौढिम्ना बहुलीकृते निपतितं सन्तापचिन्ताकुलं मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः कर्पूरैरमृतैर्जगज्जननि ते कामाक्षि चन्द्रातपैः मुक्ताहारगुणैर्मृणालवलयैः मुग्धस्मितश्रीरियम् श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः तत्तादृङ्ममतापशान्तिविधये किं देवि मन्दायते चेतशीतलयन्तु नः पशुपतेः आनन्दजीवातवः नम्राणां नयनाद्वसीमसुशरश्चन्द्रातपोपक्रमाः संसाराख्यसरोरुहाकरखलीकारे तुषारोत्कराः कामाक्षी स्मरकीर्तिबीजनिकराः त्वन्मन्दहासाङ्कुराः सूतिश्वेतिमकन्तलस्य वसतिः शृङ्गारसारश्रियः पूर्तिसूक्तिझरीरसस्य लहरी
कारुण्यपाथोनितेः वाटी काचन कौसुमी मधुरिम स्वाराज्यलक्ष्म्यास्तव श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी क्रीडालोलकृपा सरोरुहमुखी सौधाङ्गणेभ्यः कवि श्रेणीवाक्परिपाटिकामृतझरी सूतिगृहेभ्यः शिवे निर्वाणाङ्कुर सार्वभौमपदवी सिंहासनेभ्यस्तव श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्कणेभ्यो नमः कवित्वश्रीमिश्रीकरणनिपुणौ रक्षणचणौ विपन्नानां श्रीमन्नलिनमसृणौ शोणकिरणौ मुनीन्द्राणाम् अन्तः करणशरणौ मन्दसरणौ मनोज्ञौ कामाक्ष्याः दुरितहरणौ नौमि चरणौ परस्मात् सर्वस्मात् अपि च परयोर्मुक्तिकरयोः नखश्रीपिर्ज्योत्स्ना कलिततुलयोस्ताम्रतलयोः निलीये कामाक्ष्याः निगमनुतयोर्नाकिनतयोः निरस्तप्रोन्मीलन् नलिनमदयोरेव पदयोः रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मथिततिमिराभ्यां नकरुजां निधेयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते यशसूते मातः मधुरकवितां बक्ष्मलयते श्रियं दत्ते चिते कमपि परिपाकं प्रथयते सतां पाशग्रन्थिं शिथिलयति किं किं न कुरुते प्रपन्ने कामाक्ष्याः प्रणति परिपाटी चरणयोः मनीषां माहेन्द्रीं ककुभमिव ते कामपितशां प्रधत्ते कामाक्ष्याः चरणतरुणादित्यकिरणः यदि ये सम्पर्के धृतरसमरन्दा कवयतां परिपाकं धत्ते परिमलवती सूक्तिनलिनी भुवनजननि भूषा भूतचन्द्रे नमस्ते कलुषशमनिकम्पा तीरगेहे नमस्ते निखिलनिगमवेद्ये नित्यरूपे नमस्ते परशिवमयि पाशच्छेदहस्ते नमस्ते।